ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु ठञधिकारे आर्ह्यप्रकरणे भवामः। तद्धितेषु ठञधिकारस्य आर्ह्यप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे सर्वादौ तत्र अस्माभिः सूत्रं पठितं संख्याया अतिशदन्तायाः कन् इति। संख्यायाः कन् स्यात् आर्ह्ये अर्थे न तु त्यन्तषदन्तायाः इति तस्य अर्थः अस्माभिः दृष्टः। पञ्चभिः क्रीतः पञ्चकः, बहुभिः क्रीतः बहुकः इति उदाहरणद्वयं दृष्टं। प्रत्युदाहरणं तु तत्र साप्ततिकः चात्वारिंशत्कः इति द्वयं दृष्टं, प्रत्युदाहरणद्वयं दृष्टं। तदनन्तरं वतोरिड्वा इति सूत्रं पठितं। वत्वन्तात् कनः इड्वा स्यात् इति तस्य अर्थः दृष्टः। तावत् इति शब्दः तच्छब्दात् वतुप्रत्यये सति सिद्ध्यति, तस्मात् तत्र ठञ् सति तत्र तस्य कादेशः भवति। तत्र नैव ठञ् न भवति, परन्तु संख्याया अतिशदन्तायाः कन् इत्यनेन कन् भवति। कनि इटि नाम कनः इटः पक्षे तावतिकः इति रूपं भवति। कन् प्रत्ययपक्षे तु तावत्कः इति रूपं तत्र भवति इति अस्माभिः पठितं। तदनन्तरं विंशतित्रिंशद्भ्यां द्वुन्नसंज्ञायाम् इति सूत्रं पठितं। तस्य सूत्रद्वयम् अस्माभिः योगविभागेन कृतं। विंशतित्रिंशद्भ्यां कन् स्यात् इति एकः तस्य विंशतित्रिंशद्भ्याम् इति प्रथमस्य सूत्रस्य अर्थः। द्वुन्नसंज्ञायाम् इत्यत्र तु असंज्ञायां द्वुन् स्यात् इति द्वितीयस्य सूत्रस्य च अर्थः दृष्टः। विंशतित्रिंशद्भ्यामेव तेनापि द्वुन् क्रियते। तत्र उक्तं कनः अयम् अपवादः भवति, द्वितीयं यत् सूत्रं भवति। तत्र डुनः पक्षे विंशकः त्रिंशकः इति रूपद्वयं साधितं। संज्ञायां तु कनः पक्षे विंशतिकः त्रिंशत्कः इति रूपद्वयं साधितं। तदनन्तरं कंसाट् टिठन् प्रत्ययः भवति आर्ह्येषु अर्थेषु गम्यमानेषु इति सूत्रम् अस्माभिः पठितं। तत्र टकारः ङीबर्थः पठितः इत्युक्तम्, इकारः उच्चारणार्थकः भवति, अतः कंसिकः कंसिकी इति उदाहरणद्वयं तत्र भवति। तदनन्तरम् अर्धा चेति वक्तव्यमिति वार्तिकम् अस्माभिः पठितम्। अर्धिकः इति पुंलिङ्गे, अर्धिकी इति स्त्रीलिङ्गे रूपम् अस्माभिः साधितं। टिठन् प्रत्ययः अत्र कृतः। तदनन्तरं वार्तिकान्तरम् अस्माभिः पठितं। कार्षापणात् टिठन् वक्तव्यः प्रतिरादेशश्च वा इति, नाम कार्षापण इत्यस्मात् आर्ह्येषु अर्थेषु टिठन् इति प्रत्ययः वक्तव्यः। कार्षापण इत्यस्य शब्दस्य तु टिठनी परतः विकल्पेन प्रति इति आदेशः विवक्तव्यः इति तस्य अर्थः दृष्टः। प्रतिकः प्रतिकी इति रूपद्वयं तत्र अस्माभिः साधितं। तदनन्तरं सूत्रं पठितं शूर्पादयन्यवरस्याम् इति। तत्र अयः पक्षे शौर्पम् इति रूपं,
ठञः च पक्षे शौर्पिकम् इति रूपम् अस्माभिः पठितम्। विकल्पेन अत्र ऐं प्रत्ययः भवति इति ज्ञातं। तात शूर्पशब्दात् आर्हियेषु अर्थेषु। ततः अस्माभिः शतमानविंशतिकसहस्रवसनादरण इति सूत्रं पठितम्। शतमानविंशतिकसहस्रवसन इति एतेभ्यः शब्देभ्यः अणप्रत्ययः भवति आर्हियेषु अर्थेषु। ततः तत्र उक्तं यत् अयम् अण् ठञ्ठक्कानाम् अपवादः भवति इति। अतः तत्र शतमानेन क्रीतं शातमानं, विंशतिकेन क्रीतं विंशतिकं, सहस्रेण क्रीतं साहस्रकं, वसनेन क्रीतं वासनम् इति एतेषु उदाहरणेषु यथा योग्यं प्राप्तान् ठञ्ठक्कान् प्रत्ययान् प्रबाध्य अण् भवति इति अस्माभिः तत्र सोदाहरणं सिद्धिः कृता। सूत्रं सोदाहरणम् अवगतम्। तदनन्तरम् अध्यर्थपूर्वद्विगोरलुगसंज्ञायाम् इति सूत्रम् अस्माभिः आरब्धं। तस्य सूत्रस्य पदच्छेदः, तत्र अनुवृत्त्यादिविचारः, सूत्रार्थश्च दृष्टः। तत्र सूत्रार्थत्वेन उक्तं यत् अध्यर्थपूर्वात् द्विगोश्च परस्य आर्हियस्य लुक् स्यात् इति तस्य अर्थः अस्माभिः तत्र दृष्टः। इदानीं तत्र उदाहरणानि अग्रे अस्य द्रष्टव्यानि वर्तन्ते। गतपाठस्य अन्ते व्याख्यायां च पङ्क्तिः इत्थम् आसीत्। अध्यर्थशब्दः पूर्वः यस्य सः अध्यर्थपूर्वः, सः च द्विगुश्च इति समाहारद्वन्द्वात् सप्तमी सौत्रं पुंस्त्वम्। ततश्च तत्र उक्तम् अध्यर्थपूर्वात् सौत्रं पुंस्त्वं तदाह अध्यर्थपूर्वात् द्विगोश्चेति आर्हियस्येति। तदनन्तरं प्रत्यासत्तिलभ्यम् इत्युक्तम्। नाम प्रत्यासत्य आर्हियस्य इति अर्थः अत्र प्राप्तः भवति। प्रत्यासत्तिशब्दार्थश्च गतपाठे अस्माभिः स्पष्टीकृतः इति एतावान् विषयः अस्माभिः अस्मिन् आर्हीयप्रकरणस्य चतुर्थे पाठे पठितः। अधुना तावत् आर्हीयप्रकरणस्यास्य तत्र पञ्चमः पाठः तत्र भवति आरब्धः। इदानीं वयम् अध्यर्थपूर्वद्विगोरलुगसंज्ञायाम् इत्यस्य सूत्रस्य उदाहरणानि पश्यामः व्याख्यातारम् अनुसरन्तः। व्याख्याता कथयति अध्यर्थकंसमिति। तत्र मूले अध्यर्थकंसमिति उदाहरणं दत्तं वर्तते। कथयति क्रमशः रूपसिद्धिं कथयन्नस्ति व्याख्याता। अध्यारूढम् अर्धं तस्मिन् अध्यर्थम् अध्यारूढं यद् भवति तद् अर्धम् इति उच्यते। नाम अध्यारूढम् अर्धं यद् वर्तते यस्मिन् तद् अध्यर्थं भवति। कथयति प्रादिभ्यो धातुजस्य वाच्यो वाचोत्तरपदलोपः इति बहुव्रीहौ। नाम एतेन वार्तिकेन अत्र बहुव्रीहिसमासः क्रियते। इदं च वार्तिकम् अस्माभिः बहुव्रीहिप्रकरणे पठितम्। तर्हि प्रकृते तत्र अध्यारूढम् अर्धम् इत्यत्र आरूढ इति यद् उत्तरपदं वर्तते तस्य लोपः वर्तते। अधि इत्येव अवशिष्यते। विग्रहः कृतः खलु अध्यारूढम् अर्धम्।
अध्यारूढ अर्ध इत्यनयोः द्वयोः पदयोः अत्र समासः भवति। पूर्वपदम् अध्यारूढ इति वर्तते। तत्र तस्मिन् पूर्वपदे अपि उत्तरपदत्वेन यत् तिष्ठति आरूढ इति तस्य वार्तिकेन लोपः भवति, बहुव्रीहिसमासश्च भवति इति तदेव कथयति। इति बहुव्रीहौ पूर्वखण्डे उत्तरपदलोपः, नाम अस्मिन् बहुव्रीहौ पूर्वखण्डे, नाम पूर्वखण्डः कः? अध्यारूढ इति शब्दः। उत्तरखण्डः कः? अर्ध इति शब्दः। खण्ड नाम पदविशेषः। तत्र उत्तरपदस्य लोपः भवति, अर्थात् आरूढ इत्यस्य लोपः भवति इत्यर्थः। कथयति सार्धम् इत्यर्थः, नाम तत्र अध्यर्थम् इत्यस्य कोऽर्थः? सार्धम् इति अर्थो भवति इति अर्थः। सम्यक्। एतावता तु अस्माकं कृते अध्यर्थ इत्यस्य शब्दस्य अर्थः, तस्य च तत्र कः समासः, कथं व्युत्पत्तिः इति सर्वम् उक्तं वर्तते। सार्धम् इत्युक्तं तस्य अर्थः, नाम अर्धसहितम् इति भावः। कथयति अध्यर्थेन कंसेन क्रीतम् इति विग्रहः। नाम यस्मिन् अर्धभागस्य आधिक्यं वर्तते, नाम सार्धत्वं यस्य वर्तते कंसस्य, तेन तादृशेन कंसेन क्रीतम् इति विग्रहो भवति। क्व? नाम अस्य रूपस्य सिद्ध्यर्थम् अयं विग्रहः क्रियते। कस्य? अर्धकंसम् इत्यत्र। समीचीनं। कथयति तद्धितार्थे द्विगुः, नाम तद्धितार्थोत्तरपदसमाहारे च इत्यनेन सूत्रेण अत्र द्विगुसमासः भवति इति भावः। समीचीनं। ततः कथयति सङ्ख्यायाः अतिशदन्तायाः कन् इति कन्, नाम अध्यर्थ, तत्र अध्यर्थ कंस तद्धितार्थे द्विगुः इति खलु उक्तम्। तद् सङ्ख्यायाः अतिशदन्तायाः कन् इत्यनेन तत्र कन् उक्तः, तेन क्रीतम् इत्यनेन वा? तथा चेत् तत्र सङ्ख्यावाचकः शब्दः कः इति जिज्ञासा खलु जायते। रूपं साधनीयमस्ति अध्यर्थकंसम् इति। एवं किल? तन्न स्यात् अत्र तु कंसशब्दः वर्तते खलु। अतः कंसाट् टिठन् इत्यनेन सूत्रेण टिठन् प्रत्ययः वक्तव्यः। तस्य टिठनः अध्यर्धपूर्वद्विगोर्लुगसंज्ञायाम् इत्यनेन सूत्रेण लुग् वक्तव्यः। किमवशिष्यते? अध्यर्थकंस इत्येव अवशिष्यते। तेन क्रीतम् इत्यस्मिन् अर्थे विहितः टिठन् प्रत्ययः लुप्तः भवति। अतः अध्यर्थकंस सु अं पूर्वरूपम् अध्यर्थकंसम् इति रूपं तत्र सिद्धं भवति। एवं किल? तत्र तदेव नाम तत्र तद्धितार्थे द्विगुः इति तु कथं वा वक्तुं शक्यते? अपि च सङ्ख्यायातिशदन्तायाः कन् इत्यनेन कन्नपि कथं वक्तुं शक्यते? तस्य अनेन इति लुगभावः इति कथयन्नस्ति। अत्र प्रायः एषा युक्तिः नास्ति इति मम भाति। कंसाट् टिठन् इति उक्तमेव वर्तते खलु। अतः कंसान्तादपि भविष्यति। कुतः? प्रागवतेः पूर्वसङ्ख्यापदानां तदन्तविधिः भवति। इत ऊर्ध्वं तु उक्तं पठितः खलु सिद्धान्तः ह्यः। इत ऊर्ध्वं तु सङ्ख्यापूर्वपदानां तदन्तग्रहणं प्रागवतेरिष्यते तच्चालुकी इति। एवं किल? लुक् तु पश्चात् भवति, ततः पूर्वं तु टिठन् भवितुम् अर्हत्येव खलु। पश्चात् तस्य लुक् भवति इति। परन्तु प्रकृतिसङ्ख्यायाः अतिशदन्तायाः कन् इत्यनेन कनः सङ्गतिः न युज्यते इति भाति।
एवं किल। तत्त्वबोधिनिकारः किं कथयति वा इति द्रष्टव्यम्। अस्तु, सद्यः अत्र कंसाट् टिठन् इत्येव भवतु। तद्धितार्थे द्विगुः सर्वं प्रायः न युज्यते इति भाति। अतः अत्र टिठन्नेव वक्तव्यः। कंसाट् टिठन् इत्यनेन, एवं खलु। कंसाट् टिठन् इति मया तत्र पादटिप्पणी दत्ता। अग्रे कश्चन विशेषः आगमिष्यति चेत् द्रक्ष्यामः। अन्यथा अध्यर्थकंस इत्यस्य शब्दस्य सङ्ख्यावाचकत्वं तथा नास्ति खलु। कथं सङ्ख्यायादिशन्तायाः कन् इत्यनेन कन् इति उक्तम् इति न युज्यते इति भाति। अस्तु, अग्रिमं रूपं पश्यामः। आं, तर्हि अध्यर्थकंसमिति सम्पन्नं, तत्र टिठन् इति प्रत्ययः कृतः, तस्य टिठनः लोपः कृतः। अध्यर्थपूर्वदिगोर्लघुसंज्ञायाम् इत्यनेन अर्धकंसम् इत्येव अवशिष्टम् इति। अध्यर्थकंसं नाम अध्यर्थकंसेन क्रीतम्, अध्यर्थेन कंसेन क्रीतम् इति। अग्रे कथयति, द्विकंसमिति द्वाभ्यां कंसाभ्यां क्रीतम् इति विग्रहः तत्र उच्यते। अत्र तु द्वाभ्यां कंसाभ्यां क्रीतम् इत्यस्मिन् अर्थे तदेव अत्र वक्तव्यं वस्तुतः। किं तद्धितार्थे द्विगुः, अत्र द्विगुसमासः वर्तते, एवं खलु। अतः अपि च कंसाट् टिठन् इत्यनेन सूत्रेण टिठन् प्रत्ययः वक्तव्यः अत्र, परन्तु अग्रे किं कथयन्नस्ति, ठको लुक्। ठक् कथं भोः? आर्हाद्गोपुच्छसङ्ख्यापरिमाणात् ठक् इत्येव ठक् मन्यमानः वर्तते वा इति। परन्तु तस्य लुक् भवति खलु। अलुकि सत्येव तत्र अस्माभिः कंसान्तादपि प्रत्ययः कर्तुं शक्यः, यदि तत्र लुक् प्रसङ्गः नास्ति इत्यपि खलु उक्तम्। अतः व्याख्यातः सम्यगेव उक्तं वा इति भाति। नाम ठकः लुक्, नाम ठक् प्रत्ययः अत्र आर्हाद्गोपुच्छसङ्ख्यापरिमाणात् ठक् इत्यनेन एव ठक् एतेन उच्यमानः वर्तते, तस्य च लुक् इति। तथा चेत् लुकि सति नाम अलुकि एव तत्र उच्यते खलु, तदन्तात् प्रत्ययः। नाम कंसाट् टिठन् इत्यनेन टिठन् कर्तव्यः यदि, तर्हि तु सः तु लुकि सति एव खलु भवति, तच्च अलुकि एव भवति खलु। अर्थात् लुकि सति न भवति, लुक् यदि नास्ति तदा भवति, अलुकि सति एव भवति। तर्हि तु गतसूत्रे अपि तत्र वस्तुतः ठगेव खलु वक्तव्यः इति मे भाति। परन्तु गतसूत्रे तु कनं वदति, अत्र ठकं वदति। सङ्ख्यायाचन्तायाः इत्यनेन वस्तुतः गत उदाहरणे अर्ध्यर्धकंस् इत्यत्र कनः प्रवृत्तिः तु सूत्रां चिन्तनीया। यतः अध्यर्धकंस् इति शब्दः कन् कथं न सम्भवति खलु। अतः अत्र एषः व्याख्याता चिन्तनीयः उभयत्रापि। नाम अध्यर्धकंसशब्दात् सः कनं वदन् अस्ति, अध्यर्धशब्दस्य कथं वा सङ्ख्यावाचकत्वम्, अध्यर्धकंस इत्यस्य कथं वा सङ्ख्यावाचकत्वम्, एवं खलु। ठकः अपि च तत्र द्वाभ्यां कंसाभ्यां क्रीतम् इत्यत्र ठकः प्रवृत्तिं दर्शयन् अस्ति। अतः तत्र अपि तर्हि औत्सर्गिकः एव प्रत्ययः कुतः नाश्रीयते। टीकान्तराणि पश्यन्नस्मि चेत् तत्र तु कंसाट् टिठन् इत्यनेन टिठन् एव उक्तः वर्तते। इत ऊर्ध्वं तु सङ्ख्यापूर्वदानाम् इष्यते तच्चालुकि। सङ्ख्यापूर्वदानां तदन्तग्रहणं
प्राग्वते रिष्यते तच्चालुकी नाम अलुकि सति, परन्तु प्रकृते तु लुकः प्रसङ्गः खलु, लुकि सति कथं वा तदन्तग्रहणं स्यात्, अतः सोऽपि पक्षः चिन्तनीयः। तथा चेत् प्रकृते औत्सर्गिकः एव ठञ् वक्तव्यः वा इति भाति। अथवा अस्माभिरेव सिद्धान्तः अत्र न गृहीतः इत्यपि भवितुमर्हति। तत्र तत्त्वबोधिनिकारः अस्मिन् विषये स्पष्टतया कथयति वा इति सन्देहः। अतः न तत्त्वबोधिनिकारेण प्रतिपादितमपि स्यात्, परन्तु सद्यः अहं द्रष्टुं न पारयन्नस्मि। अत्र बहवः विचाराः सन्ति, महान्तः विचाराः सन्ति। तर्हि तत्त्वबोधिनीं बालमनोरमां परित्यज्य तत्त्वबोधिनी एव तत्र ग्राह्या भवेत् कदाचित्। सम्यक्। मूले तु विवादः एव नास्ति, मूले तु सः प्रत्ययः एव नोक्तः। आर्ह्ये यः प्रत्ययः विधीयते यस्य च लोपः अध्यर्थपूर्वदिगूर्लुकसंज्ञायाम् इत्यनेन भवति तन्न उक्तमेव। साक्षात् तत्र तु निष्पन्नं यद् उदाहरणं भवति तदेव निष्पाद्य अस्माकं पुरतः प्रदत्तं वर्तते। वा न वा? अतः प्रकृते कञ्चेत् कथं साध्यते, अपि च द्विकंस् इत्यस्मात् ठक् चेत् केन विधीयते। ठक् चेत् उत्सर्गः एव, नाम तद् ठञः अपवादः यः ठक् उक्तः पूर्वं सः एव। परन्तु तत्रापि तदेव नाम किमुक्तम्, आर्हाद् गोपुच्छसङ्ख्यापरिमाणात् ठक्, तत्र सङ्ख्यायाः तु निषेधः खलु कृतः वर्तते, अतः ठक् कथम्? आर्हाद् गोपुच्छसङ्ख्यापरिमाणात् ठक्, आर्हादगोपुच्छ नाम अगोपुच्छसङ्ख्यापरिमाणात् ठक्, सः अगो अर्थात् नाम न निषेधः, सः तत्र गोपुच्छसङ्ख्या अपि च परिमाणवाचिनः ये शब्दाः सन्ति तैः सह अपि तस्य सम्बन्धः भवति। अतः औत्सर्गिकोऽपि अत्र ठक् यः विहितः सः अपि चिन्तनीयः इत्येव मम भाति। अतः व्याख्याता नितान्तमत्र चिन्तनीयः वर्तते इत्येव कथयामि। अवश्यमेव अत्र अस्माभिः तत्र औत्सर्गिकः ठञा वा निर्वाहः कर्तव्यः, अथवा औत्सर्गिकेण ठञा वा अथवा तदन्तविधिः यदि भवति तर्हि तु कंसाट् टिठन् इत्यनेन टिठना एव तत्र प्रवृत्तिः कर्तव्या। अन्यैः टीकाकारैः टिठन् आश्रितः वर्तते इति अहं पश्यन्नस्मि। अतः सद्यः सः भवतु, अग्रे कश्चन विशेषः यदि स्यात् तर्हि पश्यामः। सद्यः तु अयं परिष्करणीयः अंशः इत्येव मम भाति। अग्रे कथयति किमपि ननु अर्धकंसम् इत्यत्रापि द्विगुत्वादेव सिद्धम् इति वाच्यम्। न अर्धकंसम् इत्यत्र प्रकृते अपि द्विगुत्वादेव सिद्धं भवति। न च एवं वक्तव्यं, नाम द्विगुत्वादेव प्रकृते अपि लुक् सिद्धः भवति। कुतः? यतः तस्य आद्यः शब्दः सङ्ख्यावाचकः वर्तते। कः? अर्ध इति न वक्तव्यम्। अर्थात् अर्धकंसं सेत्स्यति, अतः सूत्रे अध्यर्थशब्दस्य नैव अध्यर्थकंसम् इति द्विगुणापि सेत्स्यति। नाम अध्यर्थकंसम् इत्यत्र लुक् प्रत्ययस्य लुक्, आर्हीयप्रत्ययस्य लुक्, तत्र यदि सूत्रं द्विगोर्लुकसंज्ञायाम् इत्यतावदपि करिष्यति चेदपि सेत्स्यति सः लुक्। अध्यर्थपूर्व ग्रहणस्य नास्ति आवश्यकता। कुतः? यतः अर्धशब्दः तत्र सङ्ख्यावाचकः अस्ति, अतः कृत्वा सङ्ख्यापूर्वञ्च द्विगु भवति इत्यतश्च कृत्वा एवं खलु।
तर्हि तत्र कथयति किं किञ्चित् सङ्ख्याकार्यं कृत्वसुजादिकम् अध्यर्थशब्दस्य नेति ज्ञापनार्थत्वात्। नाम किञ्चित् सङ्ख्याकार्यं नाम किञ्चित् सङ्ख्यायाः किञ्चित्त्वं वर्तते, पूर्णतया न भवति। अर्ध इति पूर्णतया सङ्ख्यात्वं न भजते, एवं खलु। तत् कृत्वसुजादिकम् अध्यर्थशब्दस्य न इति। नाम कृत्वसुजादिकं किञ्चित् सङ्ख्याकार्यं कृत्वसुजादिकञ्च, नाम कृत्वसुचि प्रत्ययश्च, किञ्चित् सङ्ख्याकार्यं यद् वर्तते तद्, अपि च कृत्वसुजादिकप्रत्ययानामपि उत्पत्तिः अर्धशब्दात् यथा न स्यात्। तदर्थं कथयति कृत्वसुजादिकम् अध्यर्थशब्दस्य नेति ज्ञापनार्थत्वात्। नाम अध्यर्थशब्दस्य एतदुभयमपि न भवति इति ज्ञापनाय अत्र अध्यर्थशब्दः पठितः वर्तते। किमुभयं न भवति? किञ्चित् सङ्ख्याकार्यं, नाम अर्धशब्दस्य तत्र अर्धशब्दमादाय तस्य सङ्ख्याकार्यत्वं न भवति। किञ्चित् सङ्ख्यात्वम् अस्य स्वीक्रियते वा, अथवा किञ्चित् इदं सङ्ख्याकार्यम् अर्धशब्दस्य न भवति। अपि च कृत्वसुजादिकं, नाम अर्धशब्दः सङ्ख्यावाचकः नास्ति, अतः कृत्वसुचिप्रत्ययः अपि अस्मात् न भवति। सङ्ख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुचि पूर्वं बहुधा तत्सूत्रं चर्चितं वर्तते, तद्धितेषु तु अग्रे पठिष्यते। अतः कृत्वसुजादिकम् अध्यर्थशब्दस्य न भवति इति ज्ञापनार्थत्वात्। नाम एतद् ज्ञापनाय एव अध्यर्थपूर्वशब्दः अत्र पठितः। तर्हि यदि किञ्चित् सङ्ख्याकार्यम् अत्र न भवति, तर्हि तु भोः अत्र द्विगुसमासः अपि न वक्तव्यः खलु। पूर्वं भवान् वदन्नस्ति, पूर्वं या पङ्क्तिः भवता उक्ता तया पङ्क्त्या सह साक्षात् भवता अनन्तरम् उच्यमानस्य सिद्धान्तस्य विरोधः अस्ति। पश्यन्तु उपरि यद् मया निराकृतं, किं तद्धितार्थे द्विगुः सङ्ख्यायाः दृन्तायाः इति कन् इति कथयन्नस्ति। वा न वा? तद्धितार्थे कथं वा द्विगुः भवता अत्र आश्रीयमाणः वर्तते? सङ्ख्यापूर्वं द्विगुः खलु, तत्र सङ्ख्यापूर्वत्वम् अपेक्षितं खलु। सङ्ख्याकार्यं तु न भवत्येव इति भवता एव उच्यमानं वर्तते। किञ्चित् सङ्ख्याकार्यं कृत्वसुजादिकं, प्रायः कृत्वसुजादिकम् इत्यस्य एव किञ्चित् सङ्ख्याकार्यमिति विशेषणं भवति इति भाति। नाम कृत्वसुजादिकमिति पूर्णतया सङ्ख्याकार्यं न भवति। किमर्थं न भवति? यतः सङ्ख्यावाचकादेव कृत्वसुजादयः प्रत्ययाः अपि भवन्ति खलु। वा न वा? अतः एकत्र तु सः स्वयमेव द्विगुं कुर्वन्नस्ति, अपरत्र द्विगुकोटौ अस्य अन्तर्भावः न भवति इति कथयन्नस्ति। एतदुक्त्वा किं न च अध्यर्थकंसम् इत्यत्रापि द्विगुत्वादेव सिद्धम् इति वाच्यम्। तर्हि यदि भवान् तद्धितार्थे द्विगुसमासम् अत्र कथयन्नस्ति पूर्वं, तदेव यत्र विप्रतिपत्तिः प्रकटिता पूर्वम् अस्ति खलु पङ्क्तिः, तद्धितार्थे द्विगुः सङ्ख्यायाः दृन्तायाः इति कन् इति। तर्हि तत्र भवान् द्विगुत्वं प्रतिपादयन्नस्ति। तर्हि अधुना अत्र एतस्य प्रत्युदाहरणस्यापि सङ्गतिः कथं वा सिद्ध्यति भोः? यथा द्विगुं निमित्तीकृत्य भवता अत्र तद्धितार्थद्विगुः इति आश्रितः, तद्धितार्थद्विगुः नाम तद्धितार्थद्विगुः इत्यनेन समासः तत्र उच्यमानः वर्तते इत्युक्तं। तद्वत् तर्हि अत्रापि द्विगुकोटौ एव तस्य अन्तर्भावः स्यात् खलु। तथा चेत् अध्यर्थपूर्व इत्यस्य ग्रहणमेव कुतः कर्तव्यम्? अनपेक्षितं खलु। अतः एतेषु कदाचित् तत्र सिद्धान्तप्रतिपादने सङ्गतिर्नास्ति इति कृत्वा एव टीकान्तरेषु अत्र अध्यर्थकंस इत्यत्र कंसात् टिठन् एव आश्रितः दृश्यते। परन्तु मम तु तत्रापि सन्देहः वर्तते। कः सन्देहः? अलुकि सति एव तदन्तस्य ग्रहणम् इत्युच्यते। प्रकृते तु लुक् भवति खलु।
प्रकृते तु लुकः प्रसङ्गः वर्तते, अथवा आदौ लुक् अस्ति वा न वा इति विचारणीयं, तदनन्तरं तत्र तदन्ततायाः ग्रहणं कर्तव्यं। तथा तु न भवति खलु। ततः पूर्वमपि अस्माभिः न चर्चितं, न च दृष्टं वा न वा। तर्हि न एषः सिद्धान्तः अत्र प्रतिपादितः, सः कदाचित् उद्ग्रन्थे अस्ति वा न वा इति तु द्रष्टव्यं। शेखरे कदाचित् भवितुम् अर्हति, अथवा अनेन व्याख्यात्रा एव तत्र तथा उच्यमानमस्ति वा इति द्रष्टव्यम्। अथवा द्विगुसमासकार्यं यद्वर्तते तद् द्विगुं निमित्तीकृत्य लुककार्यापेक्षया भिन्नत्वं भजते वा इत्यपि कदाचित् न स्यात्। यतः द्विगुत्वम् उभयत्र द्विगुत्वम् आश्रित्य एव तत्र कार्यं क्रियते खलु। अतः अत्र सन्ति एते विचारणीयाः अंशाः। अत्र व्याख्याता चिन्त्यः इत्येव अहं कथयामि। तथापि अध्यर्थपूर्वद्विगोर्लघुसंज्ञायाम् इत्यनेन सूत्रेण तत्र लुक् तु भवति। आर्हीयः प्रत्ययः यः अत्र भवति तस्य लुक् तु भवति। सम्यक् भवतु। तर्हि अत्र व्याख्यातुः अनुसारं ठकं वा आश्रयामः, कनं वा आश्रयामः उदाहरणद्वये, अथवा व्याख्यान्तरे उक्तं टिठन् वा आश्रयामः, कश्चन वा आर्हीयः प्रत्ययः भवति, तस्य लुक् तु भवति, तत्तु सत्यम्। अतः अध्यर्थकंसं द्विगंसम् इति रूपं तत्र सिद्धं भवति। यत्तु व्याख्यात्रा अर्धशब्दविषये अत्र उक्तं वर्तते, यत्किञ्चित् सङ्ख्याकारं कृतुसुजादिकम् अर्धशब्दस्य नेति ज्ञापनार्थत्वात्, नाम एतस्य ज्ञापनाय अत्र अर्धशब्दः गृहीतः वर्तते। सः विचारः उद्ग्रन्थेऽपि विचारितः अस्ति वा इति द्रष्टव्यं। किमुक्तं, न च अध्यर्थकंसम् इत्यत्रापि द्विगुत्वादेव सिद्धमिति वाच्यम् इति। एवं खलु। नाम तथा न सम्भवति। कुतः? यतोहि किञ्चित् सङ्ख्याकार्यं कृत्वसुजादिकम् एतद् भिन्नं नास्ति। प्रायः अहं तस्य आशयं ग्रहीतुम् इदानीं किञ्चित् अत्र अवगमनं प्राप्तवान् इति चिन्तयामि। पश्यन्तु, किञ्चित् सङ्ख्याकार्यं कृत्वसुजादिकम् इति वस्तुतः एकः एव विषयः। आदिशब्देन तत्र अन्यानि अपि कार्याणि गृहीतुं शक्यन्ते। नाम कृत्वसुजादीनि इमानि कार्याणि किञ्चित् सङ्ख्याकार्यत्वं भजन्ते। पूर्णतया सङ्ख्याकार्यत्वं नास्ति एतेषां सुजादिनां। कथं नास्ति तत्तु प्रतिपादनीयं। परन्तु तद् नाम कृत्वसुज इत्यादि प्रत्ययः अर्धशब्दान् न भवति इति ज्ञापनाय अध्यर्थपूर्वग्रहणं सूत्रे कृतं वर्तते। अत्र उद्ग्रन्थस्तु द्रष्टव्यः। एवं खलु। तथा चेत् अध्यर्थपूर्वशब्दस्य एतेन सङ्ख्यावाचकत्वम् आश्रितं पूर्वम्। अतः एव तद्धितार्थे द्विगुः अध्यर्थपूर्व इत्यस्य न सत्यम् अध्यर्थपूर्व अध्यर्थशब्दस्य तत्र द्विगुत्वम् आश्रितम् एतेन, नाम अध्यर्थशब्दस्य सङ्ख्यात्वम् एतेन स्वीकृतं। सङ्ख्यात्वं स्वीकृतम्, अतः एव तत्र तद्धितार्थे द्विगुः इत्यस्य सङ्गतिः खलु जाता। अत एव च तेन तत्र अतिसन्तायाः कन् इत्यनेन कन् प्रतिपादितः, तस्य च अनेन लुक् प्रतिपादितः इति। अतः वस्तुतः व्याख्यातुः सिद्धान्तः एषः, नाम तदेव उपपादयितुं शक्यः यदि प्रकृते तत्र अध्यर्थ इत्यस्य शब्दस्य सङ्ख्यावाचकत्वम् अङ्गीक्रियेत। परन्तु तस्य तद्विषये एषः किं कथयन् अस्ति चेत् सार्धम् इत्यर्थः इत्यपि अर्थं कथयन् अस्ति। अध्यर्थशब्दस्य सार्धम् इत्यपि अर्थं कथयन् अस्ति। तर्हि सार्धम् इत्येव यदि अर्थः कथनीयः, तर्हि कथं वा तत्र तन्नाम सङ्ख्यार्थत्वं कथं वा आगच्छति, अथवा अर्थेन सहितं सार्धम् इति वा अर्थं पुरस्कृत्य एकसङ्ख्या या वर्तते तस्याः अर्धत्वं, तस्याः समांशभागः यः वर्तते तस्य सः अर्धशब्देन उच्यते, अतः सङ्ख्यात्वम् अत्र गम्यमानं वर्तते इति प्रायः व्याख्यात्रा अत्र अर्थः स्वीकृतः वर्तते इति अहम् इदानीम्
अनुभवामि। अतः एतेन पूर्वं दिगुः आश्रितः, ततश्च सङ्ख्यायाः दृढन्तायाः कनित्यनेन कनपि आश्रितः इति। सम्यक्। द्वाभ्यां कंसाभ्यां क्रीतम् इत्यत्र तु प्रायः ठक् यः ठकोलुक् इति यः कथयन् अस्ति तत्तु प्रायः एषः तदेव तदेव आरहादगोपुच्छसङ्ख्यापरिमाणः ठक् इति ठकः तेनैव ठकमत्र वदन्नस्ति इति च भाति। एवं खलु। परन्तु द्वाभ्यां कंसाभ्यां क्रीतम् इत्यत्र आम्, एवं वक्तव्यसत्यपि प्रकृते द्विगुः अस्ति एव खलु। द्वाभ्यां कंसाभ्यां क्रीतम् एवमपि अत्र द्विगुर्वर्तते एव। ततश्च प्रकृते ठक् एतेन उच्यमानः वर्तते। तस्य च लुक् एतेन सूत्रेण अध्यर्थपूर्वदिगोर्लुक् इत्यनेन सूत्रेण वक्तव्यः इति उच्यते। तदेव व्याख्यात्रा यज्ञापकम् अग्रे दत्तं वर्तते खलु। किञ्चित् सङ्ख्याकार्यं कर्तुसुजादिकम् अध्यर्थशब्दस्य नेति ज्ञापनार्थत्वात् इति ज्ञापकं पुरस्कृत्य कदाचित् व्याख्यातुः वचनस्य सङ्गतिः कर्तुं शक्यते। परन्तु इदं ज्ञापनं यद् व्याख्यात्रा अत्र उक्तं वर्तते तत्र उदग्रन्थस्थं प्रमाणं तु अस्माभिः सङ्कलनीयमेव स्यात् इति तदर्थम् उदग्रन्थाः अपि सकृत् द्रष्टव्याः स्युः। अस्तु, अलं प्रकृते एतेन विचारेण इदानीं वयम् अग्रे गच्छामः। पाञ्चकपालिकं मूले किमुक्तं? मूले प्रत्युदाहरणविषये चर्चिते। संज्ञायां तु पाञ्चकपालिकम् इति संज्ञायां गम्यमानायां तु लुक् न भवति इति। यतः अध्यर्थपूर्वद्विगोर्लुक् असंज्ञायां द्विगोर्लुगसंज्ञायाम् अर्थात् लुक् असंज्ञायाम् इत्युक्तं। तत्र कथयति व्याख्या पाञ्चकपालिकम् इत्यत्र पञ्चकपालाः एवं खलु। पञ्चपश्र इति जातं वर्तते। तस्य किञ्चित् लेखनदोषः अस्ति। भवतां पुस्तके चेत् सम्यक्, तर्हि चिन्ता नास्ति। अन्यथा पश्र इत्यस्य स्थाने पञ्च इति क्रियताम्। पञ्चकपालाः परिमाणम् अस्यति विग्रहे तद्धितार्थः इति द्विगुः अर्थात् तद्धितार्थोत्तरप्रथमाहारे च इत्यनेन सूत्रेण द्विगुः भवति। अत्र युज्यते। साक्षात् पञ्च इति शब्दः सङ्ख्यावाचकः अस्ति। अग्रे कथयति तदस्य इति ठञ् तदस्य परिमाणम् इत्यनेन सूत्रेण ठञ् प्रत्ययः भवति। एवं खलु। अग्रे कथयति सङ्ख्यासंज्ञासूत्रभाष्ये तु अध्यर्थपूर्वात् इति पाठो दृश्यते इति। अस्तु, एषः भिन्नः विचारः इतः आरब्धः। परन्तु पूर्वं किमुक्तं? ठञ् प्रत्ययः भवति इत्युक्तम्। एवं खलु। तर्हि तत्र तदेव पञ्चकपालाः परिमाणम् इत्यस्मिन् अर्थे तदेव परिमाणार्थे तदस्य परिमाणम् इत्यनेन ठञ् प्रत्ययः भवति। काः तत्र सुब्लुक् इत्यादिकं कृत्वा पञ्चकपाल इत्यस्मात् शब्दात् ठञ् प्रत्ययः भवति इति। तद्धितेषु चामादेः इत्यनेन आदिवृद्धिर्जायते। पाञ्चकपाल इक पाञ्चकपाल इक पाञ्चकपालिक सुप्रत्ययः अन् पूर्वरूपं च विधाय पाञ्चकपालिकम् इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रे कथयति सङ्ख्यासंज्ञासूत्रभाष्ये तु कश्चन अन्यः विशेषः यः मूलेन उक्तः तं विशेषं कथयन्नस्ति। सङ्ख्यासंज्ञासूत्रभाष्ये तु नाम बहुगणवतुरतिसङ्ख्या इत्यनेन खलु सङ्ख्यासंज्ञा क्रियते। तस्मिन् सूत्रभाष्ये तु अध्यर्थपूर्वात् इति पाठो दृश्यते। अध्यर्थपूर्वद्विगोर्लुगसंज्ञायाम् अध्यर्थपूर्वात् इति पाठो दृश्यते। अस्माकं पाठः कः अस्ति? अध्यर्थपूर्वद्विगोर्लुगसंज्ञायां। तत्र अध्यर्थपूर्वात् द्विगोर्लुगसंज्ञायाम् इति दृश्यते। द्रष्टव्यः तत्रत्यः पाठः अपि। कथयति न च द्वाभ्याम् अस्तु, न पाठभेदः चर्चितः अस्यां पङ्क्त्यां तावदेव। अग्रे आगच्छन्तु। न च द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पं
आम्, एतेन या इदानीं या पङ्क्तिः इदानीम् अस्ति खलु, तत्र अस्माकं विगतपाठे इत ऊर्ध्वं तु सङ्ख्यापूर्वदानां तदन्तग्रहणं प्रागवतेरिष्यते तच्चालुकि, ततोपि गतपाठे प्रायः पारायणिकः द्वैपारायणिकः, तत्र एका शङ्का जाता आसीत् खलु, अलुकि किं द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पं द्विशूर्पेण क्रीते तु शूर्पादन्यत्रस्यामिति मा भूत् किन्तु ठञ्येव द्विशौर्पिकम् इत्यत्र कथं वा पुनः ठञ् इति शङ्का जाता अस्ति खलु, तस्याः अत्र एतया पङ्क्त्या समाधानं लभ्येत इति अहं चिन्तयामि। ध्यानेन शृणुमः, तां च शङ्कां मनसि स्थापयामः। पश्यन्तु किं कथयति। न च द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पं तेन क्रीतं द्वैशौर्पिकम् इति पूर्वोक्तोदाहरणे, नाम पूर्वं कुत्र उक्तम् उदाहरणमिदं तदेव, इतोर्ध्वं तु सङ्ख्यापूर्वदानां तदन्तग्रहणं प्राग्वतेरिष्यते तच्चालुकी इत्यत्र द्विशौर्पिकम् इति साधितम् आसीत् खलु। कथयति इति पूर्वोक्तोदाहरणे ठञो लुक् स्यात् इति वाच्यं, नाम ठञः अपि लुक् स्यात्, नाम तत्र इदमेव खलु, एषा एव शङ्का खलु कृता। यथा द्वाभ्यां शूर्पाभ्यां कृतम् इत्यत्र अयः ठञः च लुक् कृतः शूर्पादिन्नगरस्याम् इत्यनेन कृतस्य अयः अथवा ठञः लुक् कृतः, तद्वत् द्विशूर्प इत्यस्मात् विहितस्य ठञः अपि लुक् कुतो न इति खलु उक्तम्। अतः प्रकृतेपि ठञः लुक् स्यात् इति न वाच्यम्, इति न च वाच्यं। कुतः? द्विगुनिमित्तस्य आर्हीयस्य लुक् इति व्याख्यानात् इत्यलम्। अत्रैव समाधानमस्ति। इदमेव च समाधानं पूर्वमपि उक्तमासीत् व्याख्यात्रा मूले, परन्तु तदा बुद्धेः जागरणं न जातमासीत्। मम, भवतां श्रोतॄणां तु जातं स्यादेव, परन्तु मम न जातमासीत्। अतः अत्र यदा गभीरेण चिन्तनं कृतं तदा ज्ञातं। पश्यन्तु, किमपि नास्ति, वदामि। किम् उच्यते? द्वाभ्यां शूर्पाभ्यां क्रीतं द्विशूर्पं खलु, वा न वा? तत्र प्रत्ययः यः कृतः तस्य लोपः जातः खलु। अत्र यौ प्रत्ययौ आगतौ तौ प्रत्ययौ द्विगुं निमित्तीकृत्य आगतौ खलु, वा न वा? नाम द्विगौ निष्पन्नात् शब्दात् खलु आगतौ ऐ अपि च ठञ्। अतः तयोः अध्यर्थपूर्वदिगोर्लुसंज्ञायामिति न लुक् कृतः। कः शब्दः सिद्धः? द्विशूर्पः। द्विशूर्पः इदानीं यः शब्दः सिद्धः वर्तते प्रकृते, सः न द्विगुः, सः तु तद्धितान्तः। यदा अत्र तद्धितप्रत्ययः कः? ऐ अपि च ठञ्, अत्रैव समाधानमस्ति। सः तु तद्धितान्तः। इदानीं तस्मात् यदा अग्रे प्रत्ययः कर्तव्यः, द्वाभ्यां शूर्पाभ्याम् इदं यत् क्रीतं तद् अस्ति द्विशूर्पं, तेन द्विशूर्पेण अपि यत् क्रीतं तद् द्विशौर्पिकम्। इदानीं यद् द्विशूर्प इति द्वाभ्यां शूर्पाभ्यां क्रीतं खलु द्विशूर्पम्, इदानीं द्विशूर्प इत्यस्मात् तद्धितान्तात्, तद्धितान्तयोः लुक् कृतः सत्यं, परन्तु तयोः अर्थस्तु तत्र विद्यमानः अस्ति खलु, वा न वा? अर्थः तत्र वर्तते, लुकि सत्यपि, प्रत्ययलोपे प्रत्ययलक्षणं। द्विशूर्पं नाम द्वाभ्यां शूर्पाभ्यां क्रीतम् इति। अथ इदानीं तद्धितान्तात् द्विशूर्प इत्यस्मात् तेन क्रीतम् इत्यस्मिन् अर्थे ठञ् प्रत्ययः भवति, न तु द्विगोः ठञ् भवति इत्येव भेदः अत्र अस्ति। सम्यक् कथयति, तदेव अतः एव कथयति तेन क्रीतं द्विशौर्पिकम् इत्यत्र पूर्वोक्त उदाहरणे ठञो लुक् स्यात् इति न वाच्यं, न च इति पूर्वमारब्धं वर्तते। तत्र कारणमिदमेव, द्विगुनिमित्तात् आर्हीयस्य लुक् इति व्याख्यानादिति अलम्। नाम द्विगुनिमित्तात् यः विहितः आर्हीयः प्रत्ययः तस्य एव लुक् भवति। प्रकृते तु द्विशूर्प इत्यस्मात्, नाम द्विशूर्पेण क्रीतम् इत्यस्मात् पुनः यद्वयं ठकं कुर्मः, सः ठक् द्विगुनिमित्तकः आर्हीयः ठक् नास्ति, परन्तु
तद्धितान्तशब्दः यः वर्तते द्विषूर्प तन्निमित्तकः आर्हीय प्रत्ययः वर्तते। अर्थात् आर्हीयनिमित्तकम् आर्हीयान्तनिमित्तकम् आर्हीयान्तनिमित्तकः आर्हीय प्रत्ययः एषः वर्तते। अधुना यः पुनः विहितः वर्तते। यथा द्वाभ्यां तत्र शूर्पाभ्यां क्रीतं तद्विषूर्पं, परन्तु द्विषूर्पं दत्वा यद् क्रीतं तत्तु भिन्नं भवत्येव खलु इत्येव भेदः अस्ति। अतः अवश्यम् अत्रत्यम् एतं विषयम् उक्त्वा, यद्यपि व्याख्यात्रा तत्रापि उक्तमासीत् एतत्, तदेव तत्र पश्यन्तु गत्वा किमुक्तं तत्र अधः द्विषौर्पिकं व्याख्यायां पश्यन्तु। तेन क्रीतम् इति ठञ् परिमाणां तस्या संज्ञाषाणयोः इत्युत्तरपदवृद्धिः। अस्य ठञो लुक् तु न भवति। कुतः? तस्य द्विगुनिमित्तत्वाभावात्। तस्य निमित्तकत्वं नास्ति। सः तु तद्धितान्तात् विहितः वर्तते। अतः आर्हीयान्तनिमित्तकत्वम् अस्य आर्हीयप्रत्ययस्य वर्तते इति भावः। अतएव मया तत्रापि उक्तमासीत्, अग्रे कश्चन विशेषः आगमिष्यति, तदा कदाचित् बुद्धेः तत्र जागरणेन विषयः कदाचित् स्पष्टः स्यात् इति। तदेव यदा अयं विचारः पुनः द्वितीयवारं पुनः श्रुतः, अरे एते तु दार्ढ्येन एतं सिद्धान्तं प्रतिपादयन्तः सन्ति, पुनः तत्त्वबोधिनिकारेणापि पूर्वमेवमेव लिखितम् आसीत्, एवं यदा दृष्टं तदा सूक्ष्मतया यदा विचारः कृतः, आम् इदम् अत्र स्वारस्यं वर्तते, तद् ज्ञात्वा ततः विचारः एषः स्पष्टतां गतः। मन्ये भवतामपि श्रोतॄणाम् अयं विचारः स्पष्टः जातः स्यात्। पूर्वमपि स्पष्टः आसीत्, परन्तु अधुनापि भवतां तु पूर्वमपि स्पष्टः जातः स्यात्, परन्तु मम अधुना स्पष्टता अत्र अधिगता वर्तते। भवतु। कथयति? आम्, तर्हि अस्मिन् सूत्रे एतावानेव विशेषः अत्र भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं वर्तते एवम्। विभाषाकार्षापणसहस्राभ्याम् इति। तत्र विभाषा इत्येकं पदं वर्तते, प्रथमाविभक्तेः एकवचनान्तम्। कार्षापणसहस्राभ्याम् इति तत्र पञ्चमी विभक्तेः द्विवचनान्तं भवति। तत्र विग्रहः कथं क्रियते चेत् कार्षापणश्च सहस्रञ्च, कार्षापणसहस्रे ताभ्यां कार्षापणसहस्राभ्याम् इतरेतरयोगद्वन्द्वः अत्र भवति। प्रकृतसूत्रं प्रति अध्यर्थपूर्वदिगोर्लघुसंज्ञायाम् इत्यस्मात् सूत्रात् अध्यर्थपूर्वद्विगोः इति पदं लुक् इति च पदम् अनुवर्तते। ततः आर्हादगोपुच्छसङ्ख्यापरिमाणाठक् इत्यस्मात् सूत्रात् आर्हात्, ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति इमानि च पदानि अत्र अनुवर्तन्ते। ततः अत्र सूत्रार्थः कर्तव्यः। व्याख्याता किं कथयति पश्यामः। विभाषा लुग्वेति आर्हीयस्येति शेषः। मूले पश्यन्तु, लुग्वा स्यात् तावदेव उक्तम्। अर्थात् कार्षापणसहस्र इत्याभ्यां शब्दाभ्यां विकल्पेन तत्र नैव विकल्पेन तत्र आर्हीयस्य प्रत्ययस्य लुग् भवति इति भावः। अस्तु, अग्रे पश्यामः किं कथयति। उदाहरणानि प्रयच्छति। किमस्ति? अध्यर्थकार्षापणम् इति। अध्यर्थकार्षापणेन क्रीतं,
कार्षापणसहस्राभ्याम् एवम् अध्यर्थकार्षापणेन क्रीतम् एवमत्र विग्रहः ज्ञेयः। एवं किल। तस्मात् प्रकृते कार्षापणात् टिठन् वक्तव्यः प्रतिरादेशश्च वा इत्यनेन सूत्रेण प्रकृते टिठन् प्रत्ययः भवति। अस्मिन् विषये अग्रे मूले एव कथयिष्यति किम् औपसङ्ख्यानिकस्य टिठनो लुक् इति विकल्पेन लुक् भवति इति भावः। तर्हि अत्र तदेव औपसङ्ख्यानिकं नाम उपसङ्ख्यानम् अस्य वर्तते इति, अथवा उपसङ्ख्यानं यस्य कृतं औपसङ्ख्यानिकं प्रकृते तदेव कार्षापणात् टिठन् वक्तव्यः प्रतिरादेशश्च वा इति पूर्वं सूत्रं पठितं खलु, तेनैव वार्तिकं पठितं खलु, तेनैव वार्तिकेन प्रकृते टिठन् प्रत्ययोऽपि भवति इति भावः। समीचीनं। तर्हि प्रकृते टिठनः यस्मिन् पक्षे टिठनः लुक् भवति तस्मिन् पक्षे अध्यर्थकार्षापणम् इत्येव रूपम्। अध्यर्थकार्षापणेन क्रीतम् अध्यर्थकार्षापणम् इत्येव। यस्मिन् पक्षेन भवति तत्र अध्यर्थकार्षापण ठ टिठनः ठ अवशिष्यते खलु, तस्य इकादेशः अध्यर्थकार्षापण इक अध्यर्थकार्षापणिका सु अं पूर्वरूपं च विधाय अध्यर्थकार्षापणिकम् इति रूपं तत्र भवति। एवं खलु। एवञ्च तदेव द्विकार्षापणिकं तदेव द्विकार्षापणेन क्रीतम् इत्यस्मिन् अर्थे टिठन् प्रत्ययः तदन्तादपि भवति। अतः लुकः पक्षे द्विकार्षापणम् इति तद्वदेव तथैव प्रयोगः। यस्मिन् पक्षे लुक् भवति तत्र तु द्विकार्षापणिकम् इति रूपं भवति। एवं खलु। ततश्च तदेव येषु सर्वेषु अपि उदाहरणेषु कः प्रत्ययः केन विधीयते यस्य च लुक् कृतः भवद्भिः तच्च उक्तमेव भवतां कृते। तदेव कथयन् अस्ति औपसङ्ख्यानिकस्य टिठनो लुक्। तत्र व्याख्याता अपि कथयन् अस्ति कार्षापणात् टिठन् वक्तव्यः प्रतिरादेशश्च वा। समग्रं न वदन् अस्ति व्याख्याता, लाघवेन वदन् अस्ति वार्तिकं। वार्तिके प्रतिरादेशश्च वा इत्यपि उक्तमेव खलु। इत्युक्तस्येत्यर्थः नाम अस्य उक्तस्य टिठनः लुक् भवति इति विकल्पेन इति तावदेव। मूले उक्तं पक्षे अध्यर्थप्रतीकं कथयति व्याख्याता प्रत्यादेशस्य टिठन् संयोग शिष्टत्वात् प्रत्यादेशपक्षे टिठनो न लुक् इति भावः इति। आं तर्हि तत्र अध्यर्थप्रतीकं द्विप्रतीकम् इति रूपद्वयं साधितं। नाम अत्र टिठनः लुक् न भवति इति कथयति प्रत्यादेशस्य नाम प्रति आदेशः कस्य भवति कार्षापण इति शब्दस्य एव भवति खलु। कार्षापणात् टिठन् वक्तव्यः प्रतिरादेशश्च वा इत्यनेन वार्तिकेन पूर्वं पठितं खलु। तत्र कथयन् अस्ति व्याख्याता प्रत्यादेशस्य टिठन् संनियोग शिष्टत्वात्। नाम टिठनि सति एव प्रत्यादेशः भवति, अन्यथा न भवति। प्रत्यादेशपक्षे टिठनो न लुक् इति भावः। नाम प्रत्यादेशः यस्मिन् पक्षे भवति तस्मिन् पक्षे टिठन् न भवति, यतः टिठनि सत्येव प्रत्यादेशः भवति इति भावः। एवं खलु। अतः तत्र अध्यर्थप्रतीकं द्विप्रतीकम् इति इमानि रूपाणि। अत्र टिठन् न लुप्यते, अन्यथा टिठन् एव नास्ति तर्हि प्रति एव न भवति इति भावः। अतः एतद्रूपद्वयमेव अत्र भवति खलु। अध्यर्थकार्षापणेन क्रीतम् अध्यर्थप्रतीकं, यतः प्रति इति आदेशः भवति। द्विकार्षापणेन क्रीतं द्विप्रतीकम् इत्यपि भवति इति। उभयत्रापि टिठनः ठ अवशिष्यते, तस्य स्थाने इकादेशः भवति। अलोपः इलोपः पूर्वदेव भवति। अध्यर्थप्रतीकं द्विप्रतीकम् इत्यादीनि रूपाणि सिद्ध्यन्ति इति अर्थः। समीचीनम्। अग्रे इति उदाहरणं तु कार्षापणशब्दसम्बद्धं सर्वमपि दृष्टं। द्वितीयः शब्दः सहस्रशब्दोऽपि वर्तते, तद्विषयेपि उच्यमानं वर्तते। किम् अध्यर्थसहस्रमिति।
कथयति शतमान इति विहितस्य अणो लुकु शतमानविंशतिकात् शतमानविंशतिकसहस्रवसनादण इति यत् सूत्रं पठितं तेन सूत्रेण प्रकृते अध्यर्थसहस्रेण यतः सहस्रशब्दः तत्र पठितः खलु अतः अध्यर्थसहस्रेण क्रीतमित्यस्मिन् अर्थे अणप्रत्ययः भवति तस्य लुक् भवति लुकः पक्षे इदम् अध्यर्थसहस्रम् इत्येव रूपम् अग्रे कथयति लुगभावे तु संख्यायाः संवत्सरसङ्ख्यस्य च इत्युत्तरपदवृद्धिः इदं सूत्रमग्रे पठिष्यते संख्यायाः संवत्सरसङ्ख्यस्य च सप्तमाध्यायस्य तृतीयपादस्य 15 सूत्रं भवति इति चिन्तयामि पठितं वा इति न स्मरामि अग्रे पठिष्यते इति चिन्तयामि अस्तु एतेन सूत्रेण उत्तरपदवृद्धिः क्रियते अणि परतः नाम यस्मिन् पक्षे अणः लुक् न भवति यतः विकल्पेन खलु एतेन लुक् विधीयमानः वर्तते अतः तत्र तन्नाम यस्मिन् पक्षे लुक् न भवति तस्मिन् पक्षे संख्याया संवत्सरसङ्ख्यस्य च इत्यनेन उत्तरपदाद्वृद्धिः भवति अतः अध्यर्धसाहस्रम् इति भवति अन्यथा आदिवृद्धौ सति आध्यर्धसहस्रम् इति अनिष्टप्रयोगः भवति स्म अध्यर्धसाहस्रम् इत्येव प्रयोगः भवति एवमेव 2,000 नाम अणः लुकः पक्षे तदेव तेनैव अण शतमानविंशतिकसहस्रवसनादण इत्यनेन एव अणि सति 2,000 इति रूपम् अणः लुक् भवति तावदेव अणि सति तु तत्र 2,000 इति रूपं तत्र सिद्धं भवति तर्हि 2,000 इत्यत्र अपि तत्र तदेव उभयपदवृद्धिः वक्तव्या वा इति भाति संख्यायाः संवत्सरसङ्ख्यस्य च एवमेव अतः उत्तरपदवृद्धौ सत्यां तदेव 2,000 इत्यपि रूपं तत्र भवति सिद्धम् इत्यर्थः सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते समीचीनम् इदानीं वयम् अग्रिमं सूत्रं प्रविशामः तस्य किञ्चित् आरम्भं कुर्मः विस्तरेण तु अग्रिमपाठे पठिष्यते सूत्रं वर्तते एवम् आम् द्वित्रिपूर्वान् निष्कात् इति सूत्रे द्वे पदे स्तः एवं सत्यं द्वित्रिपूर्वात् इति एकं पदं भवति पञ्चमी विभक्तेः एकवचनान्तं भवति निष्कात् इति अपि पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति सम्यक् तत्र द्वित्रिपूर्वात् अस्य विग्रहः द्वौ च त्रयश्च द्वित्रयः पूर्वं यस्मिन् सः द्वित्रिपूर्वः तस्मात् द्वित्रिपूर्वात् इति प्रकृते बहुव्रीहि समासः भवति इतरेतर योगद्वन्द्वगर्भबहुव्रीहि समासः भवति एवं खलु ततश्च प्रकृते विभाषा कार्षापणसहस्राभ्याम् इत्यस्मात् विभाषा अध्यर्थपूर्वद्विगोर्लुकसंज्ञायाम् इत्यस्मात् अध्यर्थपूर्वद्विगोः अपि च लुक् इत्यनयोः अनुवर्तनम् आर्हादुगोगुच्छसङ्ख्यापरिमाणात् ठक् इत्यस्मात् ठक् इत्यस्य अनुवर्तनं नैव इत्यस्मात् आर्हात् इत्यस्य अनुवर्तनं भवति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतेषां च अत्र अनुवर्तनं भवति समीचीनं तत्र मूले सूत्रार्थः तावानेव उक्तः लुग्वा स्यात् शेषपूर्णेन नाम एताभ्यां शब्दाभ्याम् आर्हीयेषु प्रत्ययेषु आर्हीये अर्थे विहितस्य प्रत्ययस्य लुग् भवति इत्यर्थः अग्रे उच्यते आर्हीयस्य इति शेषः इति सूत्रार्थः उदाहरणानि वयम् अग्रिमे पाठे द्रक्ष्यामः अद्यतनपाठः अत्रैव उपसंह्रियते मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।